ओम मुनित्रयं नमस्कृत्य सूक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। तद्धितप्रकरणे अपि रक्ताद्यर्थकप्रकरणम् अस्माभिः पठ्यमानं वर्तते। अस्य प्रकरणस्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे वयं तत्र सर्वादौ आग्रहायण्यश्वत्थाट्ठक् इति सूत्रं पठितवन्तः। तत्र आग्रहायणी अश्वत्थ इति आभ्यां शब्दाभ्यां सास्मिन् पौर्णमासी इत्यस्मिन् अर्थे ठक् प्रत्ययः भवति इति अस्माभिः पठितं। तर्हि तत्र रूपद्वयं साधितम्। आग्रहायणिको मासः इत्येकम्, अपि च तत्र अश्वत्थः मासः इति च अपरम्। तत्र अग्रे हायनम् अस्याः इति आग्रहायणी इति रूपं साधितं। तत्र प्रज्ञादित्वात् अस्माभिः स्वार्थे अणप्रत्ययः पठितः। ततश्च तत्र पूर्वपदार्थसंज्ञायाम् इति पठितः अणत्वविधिः अपि अणत्वार्थम् अस्माभिः स्मृतः। ततश्च तत्र अश्वत्थेन युक्ता पौर्णमासी अश्वत्थः इति भवति। नाम सा पौर्णमासी पुल्लिङ्गेनैव व्यवह्रियते। ततश्च तत्र अश्वत्थः पौर्णमासी, अश्वत्थः इत्याख्यः पौर्णमासी यस्मिन् मासे सः मासः आश्वत्थिकः। तत्र निपातनात् पौर्णमास्यामपि लुप् भवति इति अस्माभिः तत्र अश्वत्थशब्दात् अणः लुपः, नाम नक्षत्राणः लुपः कश्चन विशेषः पठितः। ततः परम् अस्माभिः सूत्रं पठितं विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति। एतेभ्यः विकल्पेन ठक् प्रत्ययः भवति सास्मिन् पौर्णमासी इत्यस्मिन् अर्थे। तत्र क्रमशः फाल्गुनिकः फाल्गुनो वा मासः, श्रावणिकः श्रावणो वा मासः, कार्तिकिकः कार्तिको वा मासः, चैत्रिकः चैत्रो वा मासः इत्यादीनि रूपाणि तत्र अस्माभिः साधितानि। ततः तत्र अस्माभिः सूत्रमारब्धं सास्यदेवता इति। सास्यदेवता इत्यस्मिन् सूत्रे विशिष्टाः केचन विचाराः अस्माभिः विहिताः। इदानीं विचारारम्भः कृत एव अस्ति। तत्र उदाहरणानि अपि साधितानि, परन्तु देवताविषये विचारः तत्र क्रियमाणः आसीत्, कर्तव्यः च वर्तते। तत्र इन्द्रो देवता यस्य अस्य इति ऐन्द्रं हविः, ऐन्द्रम् इति रूपं साधितम्। एवमेव पशुपतिः देवता अस्य इति पाशुपतम्। एवमेव बृहस्पतिः देवता अस्य इति बार्हस्पत्यं, पाशुपतम् इत्यत्र अश्वपत्यादिभ्यश्च इत्यनेन अण बार्हस्पत्यम् इत्यत्र तु पत्युत्तरपदलक्षणः ण्यः, अर्थात् दित्यपत्युत्तरपदान्यः इत्यस्मात् सूत्रात् णि प्रत्ययो भवति इति अस्माभिः तत्र पठितम्। ततः च देवताशब्दविषये स्पष्टता क्रियमाणः अस्ति मूलकारेण। त्यज्यमानद्रव्ये उद्देश्यविशेषो देवता इति। नाम यम् उद्दिश्य अस्माभिः हविः पदार्थः अथवा हविर्द्रव्यं समर्प्यमाणं वर्तते अग्नौ, अथवा समर्पणं यस्मै क्रियमाणं भवति सः देवता भवति इति देवताशब्दविषये प्रथमं यद्वाक्यं मूले उक्तं, देवता इत्यस्य अर्थप्रकटनविषये प्रथमं यद्वाक्यं मूले उक्तं तद्वाक्यसम्बद्धः
विमर्शः अस्माभिः व्याख्यायां क्रियमाणः आसीत्। तत्र च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्: हविशेषं ऋत्विग्भ्यः ददाति विप्राय गान् ददाति इत्यादौ ऋत्विग् विप्रादेर्देवता व्यावृत्तये विशेषग्रहणं। नाम त्यज्यमानद्रव्ये उद्देश्यविशेषो देवता इत्यस्मिन् वाक्ये विशेषग्रहणम् एतदर्थं कृतं वर्तते इति एतावान् विषयः अस्माभिः गतपाठे पठितः। इदानीं सास्यदेवता इत्यत्र देवताशब्दस्य अर्थकथनपरकः यः प्रसङ्गः प्रचलति तं प्रसङ्गम् आदाय वयम् अग्रे चिन्तनम् इदानीं करिष्यामः। एवञ्च तद्धितेषु रक्ताद्यर्थकप्रकरणस्यास्य तत्र अयं नवमः पाठः तत्र भवति आरब्धः। अतः अस्मिन् नवमे पाठे तत्र वयं व्याख्यायाम् अग्रिमां पङ्क्तिं सरामः, अग्रिमां पङ्क्तिं पश्यामः, पठामः। तत्रुच्यते त्यज्यमानहविस्साध्यः। एषा पङ्क्तिः किञ्चित् गतपाठे अपि स्पृष्टा आसीत्, परन्तु अस्याः पङ्क्तेः विशिष्य अर्थः तत्र अस्ति द्रष्टव्यः। किं कथयति पश्यन्तु। किं कथयति नाम त्यज्यमानहविस्साध्यः अस्मदाद्यः प्रत्यक्षः यः तृप्त्याद्युपकारः, नाम तृप्त्यादीनाम् उपकारकः जनकः भवति इति, उत्पादकः भवति। कः? प्रत्यक्षः। कीदृशः? त्यज्यमानहविस्साध्यः। अस्माभिः यः तत्र हविः त्यज्यते, समर्प्यते, तेन तृप्तिं प्राप्नोति यः देवः। तादृशः तृप्त्याद्युपकारः नाम तत्र अस्य तृप्त्याद्युपकारः इत्यस्य अर्थः एवमपि गृहीतुं शक्यते। नाम अस्माकं नाम सः तृप्तिद्वारा तृप्त्यादिद्वारा अस्माकं कृते अस्माकम् उपकारं करोति यः, अथवा जायते येन। उपकारस्य कर्ता वस्तुतः कः? देवता। तदाश्रयः देवता, तस्य आश्रयः देवता भवति। कस्य? तृप्त्याद्युपकारस्य इति। अर्थात् भावः अत्र एवमस्ति: अस्माभिः यज्ञे हविः यत् समर्प्यते, यत् स्थाप्यते, तेन देवताः तत्र तृप्तिं भजन्ते। एवं किल? यथा अग्निः देवः अस्ति, वायुः देवः अस्ति, सूर्यः देवः अस्ति, पृथ्वी इति देवता वर्तते, बह्व्यः देवताः वर्तन्ते, जडदेवताः वर्तन्ते, चेतनाः देवाः अपि वर्तन्ते। वायु अग्नि इत्यादयः जडदेवाः वर्तन्ते। अतः एते तृप्तिं भजन्ते। तृप्तिः नाम एतेषां शुद्धीकरणं भवति। येषु विद्यमानं मालिन्यं नश्यति। मालिन्यनाशेन अस्माकं लाभः भवति, अस्माकम् उपकारः भवति। सम्यक् कथयति। सः सद्यः अस्माकं प्रत्यक्षः न भवति, नाम तत्समये प्रत्यक्षतया न दृश्यते। तत् किमुक्तम्? अस्मदाद्यप्रत्यक्षः। अस्माकं तथा तत्समये तस्य अस्माभिः तत्र तत्प्रत्यक्षं कर्तुं न शक्यते। तस्य परिणामः पश्चात् ज्ञायते। तादृशस्य उपकारस्य, तृप्तिजनकस्य उपकारस्य यः आश्रयः वर्तते, सः अथवा या आश्रयभूता वर्तते, सा देवता इत्युच्यते। सम्यक्। इति एकः विषयः उक्तः। अपरश्च मन्त्रस्तुत्या चेति, तत्र मूले एव उक्तं। किं पश्यन्तु, मन्त्रस्तुत्या च इति। एवं खलु?
कथयति अग्निमीळे पुरोहितम् अग्निमीळे पुरोहितम् इत्यपि पाठः श्रूयते। मीळे इत्यपि पाठः भवति। ळ इति वेदे व्यवह्रियमाणः कश्चन विशिष्टः वर्णः, क्वचित् डकारत्वेनपि पाठः दृश्यते। कथयति अग्निमीळे पुरोहितम् इत्यादिमन्त्रेषु यज्ञपुरोहितत्वादिगुणविशिष्टत्वेन या प्रतिपाद्यते सापि देवता इत्यर्थः। यज्ञपुरोहितत्वादिगुणविशिष्टेन कः सः यः अग्निः वर्तते, यज्ञस्य पुरोहितत्वादयः ये गुणाः वर्तन्ते तद्विशिष्टत्वेन तत्सहितत्वेन या प्रतिपाद्यते सापि देवता भवति इत्यर्थः। समीचीनं। तत्र नाम येन मन्त्रेण वयं किं तत्र उक्तं पश्यन्तु, मन्त्रस्तुत्या चेति। येन मन्त्रेण देवविशेषस्य वयं स्तुतिं कुर्मः, सः अपि तत्र देवता इत्युच्यते। नाम यः मन्त्रः यस्य यद्देवताविषयकः वर्तते, यद्देवतासम्बद्धः वर्तते, यथा अग्निमीळे पुरोहितम् इत्यत्र अग्निः देवता इत्युच्यते। सम्यक्। अतः तत्र अस्माभिः तत्र यज्ञस्य पुरोहितत्वादिगुणविशिष्टत्वेन यः तत्र मन्यते, तत्र अस्ति खलु समग्रं मन्त्रं यदि पठन्ति तदा ज्ञायते अग्निमीळे पुरोहितं, सः पुरोहितोऽपि वर्तते। कः सः अग्निः? पुरोहितशब्दस्य विस्तरेण निर्वचनं यदि द्रष्टव्यं तर्हि निरुक्तग्रन्थः उद्घाट्य द्रष्टव्यः। समीचीनं। यजमानस्य गृहे यज्ञकर्म कारयति यः सः अपि पुरोहितः भवति, परन्तु क्वचित् साक्षात् देवतानामपि विशेषणं, यथा प्रकृते अग्नीति देवस्य विशेषणं पुरोहित इति शब्दः अस्ति। अतः तादृशयज्ञपुरोहितत्वादिगुणसहितः सः अग्निः यः मन्त्रेण स्तूयमानः वर्तते, अथवा तस्य मन्त्रस्य सम्बद्धः यः देवविशेषः वर्तते सा अपि देवता इत्युच्यते। अतः प्रकारद्वयेन अस्माभिः देवता इत्यस्य शब्दस्य अर्थः तत्र मन्तव्यः। तत्र उदाहरति ऐन्द्रो मन्त्र इति। कथयति इन्द्रस्तुत्यको मन्त्र इत्यर्थः। एवं खलु। इन्द्रः स्तुत्यः येन मन्त्रेण, सः मन्त्रः इन्द्रस्तुत्यकः मन्त्रः। एवं खलु इति तत्र उच्यते। एवं तर्हि तत्र त्यज्यमाने प्रथमे वाक्ये देवता इत्यस्य यत् निर्वचनं कृतं, निर्वचनं नाम यः तत्र अर्थविशेषः यः उक्तः, तत्र त्यज्यमानद्रव्ये उद्देश्यविशेषो देवता इति, तस्य उदाहरणं तु तत् इन्द्रो देवता, अस्य ऐन्द्रं हविः अथवा पाशुपतं बार्हस्पतं। मन्त्रस्तुत्या वा देवता, मन्त्रस्तुत्या मन्त्रद्वारा यः स्तूयते सः यः देवता, यः स्तूयते सोऽपि देवता भवति। अतः सास्य देवता इत्यस्मिन् अर्थे तत्रापि प्रत्ययः भवति। अतः ऐन्द्रः मन्त्रः इत्यपि तत्र प्रयोगः सिद्ध्यति। सास्य देवतास्य नाम सा नाम इन्द्रः देवता अस्य मन्त्रस्य अस्ति, अथवा एतन्मन्त्रसम्बद्धः देवता इन्द्रः वर्तते इति तत्र इन्द्रशब्दात् अणप्रत्ययः अणिसति, आदिवृद्धिः अकारलोपे च सति ऐन्द्रः इति प्रयोगः सिद्धः भवति। क्षन्तव्य ऐन्द्रः मन्त्रः नाम एषः मन्त्रः कीदृशः ऐन्द्रः अस्ति, तर्हि कः बोधः जायते, नाम इन्द्रसम्बद्धः एषः मन्त्रः वर्तते इत्यर्थः। समीचीनम्। एवञ्च तत्र
देवताशब्दविषये अत्र स्पष्टता कर्तव्या, येन उत्तरोत्तर अग्रे अग्रे यानि सूत्राणि अस्माभिः पठिष्यन्ते तेषु सूत्रेषु काचित् स्पष्टता स्यात् इति एतदर्थम्। सम्यक्। इदानीम् अग्रे अग्रिमविचाराय अवतरणिकां बध्नन् कथयति व्याख्याता। किं कथयति पश्यन्तु। ननु आग्नेयो वै ब्राह्मणो देवतया, एषः आग्नेयः ब्राह्मणः देवतया अस्ति, नाम देवतायाः द्वारा एषः आग्नेयः ब्राह्मणः वर्तते इति तत्र कथयति। इत्यत्र कथं देवता तद्धितः? देवता तद्धितः कुत्र वर्तते? आग्नेयः इत्यत्र कथयति। अत्र अग्नेर्हविरुद्देश्यत्वस्य मन्त्रस्तुत्यत्वस्य च अभावात्, नाम अस्मिन् वाक्ये आग्नेयः वा ब्राह्मणः, आग्नेयो वै ब्राह्मणः, प्रकृते आग्नेयः कः वर्तते? ब्राह्मणः वर्तते। एवं खलु? अपि च अस्मिन् वाक्ये अग्नेः हविरुद्देश्यत्वं नास्ति। नाम हविः पदार्थः अस्माभिः समर्पणीयः वर्तते, अग्नये समर्पणीयः वर्तते इति अग्निम् उद्दिश्य तत्र न कथयामः। किञ्च मन्त्रस्तुत्यत्वस्य अपि तत्र प्रसङ्गः नास्ति। अग्निः देवता अस्य मन्त्रस्य इति आग्नेयः मन्त्रः इत्यपि वाक्यं दृष्ट्वा वयं न वक्तुं शक्नुमः। किञ्च आग्नेयः वै ब्राह्मणः देवतया इति वाक्यं दृष्ट्वा प्रकृते अग्निः यः अस्ति तस्मै हविः पदार्थः समर्प्यमाणः वर्तते इत्यपि प्रकृतवाक्ये प्रसङ्गः नास्ति। एवं खलु? तर्हि तत्र पृच्छ्यते पूर्वस्मिन् वाक्ये व्याख्यात्रा कथं देवता तद्धितः, नाम आग्नेयः इत्यत्र देवता तद्धितः, नाम अग्निशब्दात् तत्र ढक् भवति इति देवता तद्धित स च ढक् सास्य देवता इत्यस्मिन् अर्थे भाव्यः, तेन ढका भाव्यं, परन्तु किमर्थं तर्हि आग्नेयः इति प्रयोगः, नाम प्रकृते कथम् अत्र आग्नेयः इति देवता तद्धितः प्रत्ययः कथं श्रूयमाणः अस्ति? नाम सास्य देवता इति अर्थः एव नास्ति अत्र। देवताशब्दस्य यथा अस्माभिः द्विधा अर्थः दृष्टः, तम् अर्थम् आदाय सास्य देवता इति सूत्रस्य प्रकृते प्रवृत्तिरेव नास्ति। तर्हि सास्य देवता इत्यस्य सूत्रस्य प्रवृत्तिरेव नास्ति। तर्हि देवतार्थे विहितः तद्धितप्रत्ययोऽपि अग्निशब्दात् ढक् इति सोऽपि कथम् अत्र स्यात् इति पृच्छ्यते। इत्यतः आग्नयो वै इति मूले पश्यन्तु। आग्नयो वै देवतया इति तु शैषिकर्थे, इति शैषिके अर्थे सर्वत्राग्नि इति ढक्। वार्तिकमग्रे पठिष्यते किं? सर्वत्राग्निकलिभ्यां ढक् वक्तव्यः इति। एवं खलु? अग्निकलिभ्यां सर्वत्र ढक् वक्तव्यः इत्यर्थः। नाम सर्वत्र सर्वेषु अपि अर्थेषु इति। तत्र शैषिकाः अपि अर्थाः अन्तर्भवन्त्येव। एवं खलु? तर्हि तत्र कथयति व्याख्याता शेषे इति सूत्रलब्धे सर्वत्राग्निकलिभ्यां ढक् वक्तव्यः इति वार्तिकम् अस्माभिः पूर्वं पठितं वा इति भाति। सर्वत्राग्निकलिभ्यां ढक् वक्तव्यः। आम्, तत्र नैव अत्रैव पठ्यमानं वर्तते इदं वार्तिकं। सर्वत्राग्नि तत्र कलि इत्यपि अस्ति। सर्वत्राग्निकलिभ्यां ढक् वक्तव्यः इति। अस्य वार्तिकस्य कः अर्थः तद् अत्र पश्यन्तु। ततः पूर्वं किम् उक्तवान् वाक्यं पश्यन्तु। आग्नेयो वै ब्राह्मणः देवतया इति तु शैषिके अर्थे, नाम शैषिकप्रकरणमग्रे पठिष्यते। तत्रापि उक्तादन्यः शेषः, नाम यः अर्थः अवशिष्टः तस्मिन् अर्थे
एते भवन्ति इत्यर्थः। नाम ढक् प्रत्ययः भवति। नाम सर्वत्र नाम सर्वेषु अपि अर्थेषु अग्निशब्दात् ढक् इति प्रत्ययः भवति इत्यर्थः। सम्यक्। तर्हि किं कथयति पश्यन्तु अग्रे। अत्र अग्नेः नैव शेषे इति सूत्रलब्धे तदभिमानिकत्वे गम्ये इत्यर्थः। नाम शेषे इति सूत्रलब्धे शैशिके अर्थे तत्र शेषे इति अधिकारः आरभ्यते खलु अग्रे। तत् अभिमानिकत्वे नाम तस्य मानत्वे गम्ये इत्यर्थः। नाम प्रकृते अस्मिन् वाक्ये अभिप्रायः एषः। अग्नयो वै ब्राह्मणः देवतया इत्यत्र शैशिकार्थः अस्ति भोः। प्रकृते सास्य देवता इति अर्थः नास्ति। नाम तमर्थम् अत्र न सः अर्थः अत्र न स्वीक्रियताम्। अत्र शैशिकार्थः अत्र वर्तते। शैशिकार्थः कः? तद्वाक्यं दृष्ट्वा एव ज्ञायते। नाम आग्नेयः वै ब्राह्मणः देवतया अयं ब्राह्मणः आग्नेयः वर्तते इति शैशिकः एव अर्थः अत्र ग्राह्यः। एवं खलु? तदभिमानिकत्वे गम्ये नाम तस्य सूत्रस्य अत्र प्रवृत्तौ गम्यायाम् इत्यर्थः। नाम अस्मिन् तत्र उदाहरणे आग्नेयो वै ब्राह्मणः देवतया इत्यत्र अग्रे गच्छति। तद् अभिमानकत्वम् इत्यस्य इतोपि अग्रे स्पष्टता भविष्यति। प्रवृत्त्यर्थः नास्ति, अन्यः अर्थः अस्ति। तद् अग्रिमया पङ्क्त्या स्पष्टः विषयः भविष्यति। किं कथयति? अग्निर्नाम यो देवता जातिविशेषः, नाम यः देवता जातिविशेषः लोकवेदसिद्धः तदभिमानिको ब्राह्मणः इति बोधः इति। ओह, तर्हि वाक्यस्य अयं विशिष्टः अर्थः अस्ति भोः। अत्र किञ्चित् अवधानं कर्तव्यं। किं कथयति? अग्निर्नाम यो देवता, कस्य वाक्यस्य अयम् अर्थः अस्माभिः पठ्यमानः वर्तते? आग्नयो वै ब्राह्मणो देवतया इत्यस्य वाक्यस्य अर्थः पठ्यमानः वर्तते। किं पश्यन्तु, अयमेव च अर्थः शैशिकः वर्तते इत्यर्थः। एतेन अग्रिमया पङ्क्त्या इयमपि पङ्क्तिः स्पष्टतां गमिष्यति। का? शेषे इति सूत्रलब्धे तदभिमानिकत्वे गम्ये इत्यर्थः। तर्हि अग्रिमां पङ्क्तिं पश्यन्तु। अग्निर्नाम यो देवता जातिविशेषः, अग्निः काचित् देवता वर्तते। देवताशब्दः तलन्तः नित्यस्त्रीलिङ्गे अस्ति इति अपि वयं जानीमः। सम्यक्। लोकवेदसिद्धः, लोके अपि वेदे अपि सिद्धः वर्तते। तदभिमानिको ब्राह्मणः, तत्सम्बद्धम् तदभिमानिकः इति खलु उच्यते। तस्य अभिमानी ब्राह्मणः इति। तस्य अभिमानी इति शब्दात्, अभिमानिन् इत्यस्मात् शब्दात् स्वार्थे कप्रत्ययः अपि वक्तुं शक्यते। तदभिमानिको ब्राह्मणः इति। अथवा तस्य अभिमानी यः, सः कः? ब्राह्मणः तदभिमानिकः इति। नाम अभिमानिको नाम तं देवं मनुते, तस्य देवस्य आराधनां करोति, तस्य देवस्य पूजां करोति, तस्य देवस्य तत्र विशिष्य साधनया लोकोपकाराय कार्याणि करोति। तत्रापि अत्र विशिष्टः अर्थः अस्ति। वेदे अग्निः इति नाम ईश्वरस्यापि वर्तते। सर्वव्यापकः यः ईश्वरः सः परमदेवता, अतः तादृशस्य अभिमानिकः अयं ब्राह्मणः इत्यपि अर्थः। भौतिकः यः अग्निः वर्तते, यः अग्निः सर्वान् पदार्थान् ज्वालयति, सः अग्निः तत्र तस्यापि उपासना भवितुमर्हति। तस्य उपासना का? नाम तद् अग्निमाध्यमेन उत्तमानि कर्माणि विधाय लोकोपकारः। यथा तस्मिन् उत्तमानां द्रव्याणां प्रक्षेपः, उत्तमानां द्रव्याणां त्यागः, तेन माध्यमेन
अग्निद्वारा एव लोकस्य अथवा वायुमण्डलस्य अथवा अस्माकं परिवेशस्य अस्मान् परितः विद्यमानस्य परिवेशस्य तत्र उपकारः कल्याणं वा एतादृश अग्नेः अपि अभिमानिकत्वम् अस्मिन् ब्राह्मणे भवितुम् अर्हति इति। अतः अयमेव वस्तुतः शैशिकः अर्थः, अयमेव च अर्थः अस्य वाक्यस्य भवति। कस्य? आग्नेयो वै ब्राह्मणो देवतया इत्यस्य अयम् अर्थः तत्र अस्माभिः बोद्धव्यः। सम्यक् इति तत्र नाम अस्मिन् सूत्रे विशेषः कश्चन अर्थगतः भवति। अतः एवं रीत्या तत्र स्पष्टता कर्तव्या। अपि च सर्वत्राग्निकलिभ्याम् इति सर्वत्राग्नि इति यद् अत्र किञ्चिदिव वार्तिकं पठितं खलु, सर्वत्राग्नि तद्वार्तिकम् अस्माभिः कुत्र पठितमासीत्? तद्धितेषु तत्र आदौ एव अपत्यादिविकारार्थसाधारणप्रत्ययपठनवेलायां तत्र पठितमासीत्। पश्यन्तु, तत्र उत्सादिभ्यो औत्सः तत्र वार्तिकं किम्? अग्निकलिभ्यां ढग् वक्तव्यः। नाम तत्र उत्सर्गेण ढग् उक्तः वर्तते। तर्हि अत्र आगत्य किमुच्यते? सर्वत्राग्निकलिभ्यां ढग् वक्तव्यः, अर्थात् तत्र उत्सर्गेण ढग् उक्तः। कस्मात्? अग्नेः अपि च कलि इत्यस्मात् च शब्दात्। प्रकृते आगत्य सर्वत्र इति शब्दः यः पठ्यमानः वर्तते, नाम सर्वत्र सर्वेष्वपि अर्थेषु। तत्र च शैशिकाः अपि अर्थाः अन्तर्भवन्ति एव। शैशिकश्च अर्थः अत्र अस्माभिः दृष्टः एव। अतः अग्निशब्दविषये कलिशब्दविषये च अयं कश्चन विचारः, अयं कश्चन तत्र विवेकः कर्तव्यः। अतः आग्नेयो वै ब्राह्मणो देवतया इति प्रयोगं दृष्ट्वा आग्नेयः इत्यत्र तु भोः कश्चन देवतार्थः न युज्यमानः वर्तते, देवतासङ्गतिः न जायमाना वर्तते, तर्हि कथं वा प्रकृते देवता तद्धितप्रत्ययः प्रयोक्तुं शक्यः इति तु न भ्रमितव्यं। कुतः? ढक् यः प्रत्ययः अस्ति सः उत्सर्गतः पूर्वमपि विहितः वर्तते। अतः उत्सर्गतः विहितस्य अस्य तत्र यत्र यत्र ये अधिकाराः भविष्यन्ति अग्रे शैशिकेष्वपि ये अर्थाः भविष्यन्ति शैशिकेष्वपि तेषु अर्थेषु इतः ढक् प्रत्ययः जायमानः भविष्यति। आम्, यत्र तु अयमेव विग्रहः क्रियते। कः? अग्निः देवता अस्य इति, अस्य हविषः इति। तत्र तु आग्नेयं हविः, तत्र देवतार्थः एव साक्षात् गम्यमानः अस्ति, अतः आग्नेयं हविः इति वक्तुं शक्नुमः। परन्तु प्रकृत उदाहरणे तथा सङ्गतिः नास्ति इति कृत्वा शैशिकार्थः अत्र अस्माभिः स्वीक्रियते। शैशिकार्थं स्वीकृत्य प्रकृते अपि आग्नेयः इति प्रयोगः साध्यते इत्यर्थः। समीचीनम्। अयं कश्चन विशेषः एतत् सूत्रगतः भवति सास्य देवता। यद्यपि एतेन सम्बद्धाः विषयाः तत्र अस्माभिः नाम देवता इति इत्यस्य यः अर्थः अस्माभिः बुद्धौ स्थापितः, सः तस्य अर्थस्य अग्रे उत्तरोत्तरं केषुचित् सूत्रेषु यावत्पर्यन्तं सास्य देवता इत्यस्य अधिकारः अग्रे गमिष्यति तावत्पर्यन्तम् अस्माभिः अत्र देवताशब्दस्य अर्थविशेषः बुद्धौ स्थापनीयः। तत्र इतः आरभ्य सास्य देवता इत्यतः आरभ्य तत्र अग्रे एकं सूत्रम् अस्माभिः पठिष्यते। महाराजप्रोष्ठपदाढ्ठञ् तावत् पर्यन्तम् अस्य सास्य देवता इति सूत्रस्य अधिकारः भविष्यति। अतः तत्र विद्यमानानि सूत्राणि अस्माभिः इदानीम् अग्रे पठिष्यन्ते। समीचीनम्। तत्र इदानीम् अग्रिमं सूत्रं वर्तते कस्येत्। सूत्रस्य पदच्छेदः द्रष्टव्यः। कस्य षष्ठीविभक्तेः एकवचनम् अस्ति। इत् इति प्रथमाविभक्तेः एकवचनम् अस्ति। समीचीनम्। आम्,
तत्र सास्य देवता इत्यनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वेपि अत्र लभ्यन्ते। तत्र किं कथयति व्याख्याता तद्द्रष्टव्यं। प्रत्ययसंनियोगेन मूले पश्यन्तु। कशब्दस्य इदादेशः स्यात् प्रत्ययसंनियोगेन इति। नाम कशब्दः अस्ति एकः, ककाराकारयोः सङ्घातः, ककाराकारसङ्घातः अर्थात् ककारेण क इति व्यञ्जनम् अकारेण युक्तं क वर्णद्वयमस्ति क अ इति। अतः तत्र अनयोः अस्माभिः नाम तत्र क इति यद्व्यञ्जनम् अस्माभिः प्रयुज्यते क इति शब्दः यः प्रयुज्यते क इति केवलं व्यञ्जनमेव न, अकारसहितः क इति प्रयुज्यते, तस्य क शब्दस्य इदादेशः। कः आदेशः? इत् इति। इत् इत्यत्र तकारः तत्र नाम तत्कालस्य एव ग्रहणाय पठितः वर्तते। तपरस्तत्कालस्य इति प्रयोजनं भवति। सम्यक्। एवञ्च अस्तु, उदाहरणं तु अस्माभिः साधनीयं वर्तते। अत्र कायं को अर्थात् ब्रह्मः देवता अस्ति इति कायं हविः इति उदाहरणं साधनीयं वर्तते। परन्तु ततः पूर्वं किमपि कथयति। प्रत्ययसंनियोगेन मूले उक्तं खलु क शब्दस्य इदादेशः स्यात् प्रत्ययसंनियोगेन। प्रत्ययः कः? तदेव सास्य देवता इत्यस्मिन् अर्थे विहितः यः प्रत्ययः, तत्र व्याख्याता स्पष्टतां कुर्वन्नस्ति। पश्यन्तु, सास्य देवता इति विहिते क शब्दात् अणप्रत्यये परे नाम क इति अकारान्तात् शब्दात् यश्च ब्रह्मार्थे उपयुज्यते क इति शब्दः, ततः अणप्रत्यये परे नाम अणप्रत्ययः यदा परतः भवति, केन विधीयते? सास्य देवता इत्यनेन। तत्संनियोगेन नाम अणप्रत्ययः अपेक्षितः, तस्य तत्र संनियोगत्वं नाम सन्निधिः तत्र अपेक्षिता। कथयति? प्रकृतेः इकारोन्तादेशः अर्थात् इकारः इ इति, इकारः अर्थात् इ इत्याख्यः अन्तादेशः इत्यर्थः, अन्तादेशः भवति इत्यर्थः। सम्यक्। कथयति? तथा च कशब्दाद् अणि प्रकृतेः इकारादेशे का स्थितिः जाता? कि अण्। आदौ क इत्यस्मात् अण्, तदनन्तरम् अकारस्य इकारादेशः अन्तादेशः एव खलु भवति। कि अ वृद्धौ आयादेशे कि अ इत्यवस्थायाम् आयादेशः खलु भवति, आदौ वृद्धिः खलु भवति। केन? तत्र कि अ इत्यवस्थायाम् आदिवृद्धिः भवति। तद्धितेषु च मादेः। अत्र यद्यपि एकः एव इकारः वर्तते, परन्तु तदेव आद्यन्तवद्भावेन स एव आदिः स एव स्वस्य अन्त्यः अपि वर्तते। अतः कै तदनन्तरम् एचोयवायावः इत्यनेन आयादेशः काय अकाय सु अं कायं। कथयति? तदेव अस्य विग्रहः उदाहरणस्य मूले दृष्टः एव खलु। को अर्थात् ब्रह्म, कः अर्थात् ब्रह्म, देवता अस्य इति कायं हविः इति। तर्हि कायमिति सिद्धं। तत्र किं कथयति? तत्र कि अ इति स्थिते यस्य चेति इकारलोपम् आशङ्क्याः। कि अ इत्यत्र यस्य इति चैतन्येन इकारस्य लोपः स्यात्। इकारस्य लोपः स्यात् यदि, तर्हि वृद्धिः कस्य कर्तव्या? तर्हि तु पुनरपि तर्हि किमवशिष्टं भविष्यति? कि इत्येव अवशिष्टं भविष्यति। एवं खलु। अतः तत्रुच्यते
यस्येति लोपात् मूले मूले पश्यन्तु यस्य इति लोपात् परत्वादादिवृद्धिः इति एवं खलु तत्र यस्येति इत्यनेन सूत्रेण इकारस्य लोपः प्राप्तः अत्र तत्र यस्येति इति सूत्रं पश्यामः चेत् षष्ठाध्यायस्य चतुर्थपादस्य 48-शततमं सूत्रं वर्तते सम्यक् अपि च तद्धितेषु चामादेः इति सूत्रं यदि पश्यामः वयं तत्तु सूत्रं सप्तमाध्याये वर्तते द्वितीयपादे वर्तते सप्तदशोत्तरशततमं च तत् सूत्रं भवति अतः तत्र परत्वात् आदिवृद्धिरेव भवति विप्रच्छेदः परं कार्यम् इकारस्य एव लोपः कर्तव्यः अस्ति इकारस्य एव च वृद्धिः कर्तव्या अस्ति अतः समानाश्रयः उभयोः वर्तते तर्हि समानाश्रये तत्र उभयोः प्राप्तौ सत्यां तुल्यबलविरोधः सञ्जातः अतः तुल्यबलविरोधे सति नियमः कृतः विप्रतिषेधे परं कार्यं परत्वस्यैव तत्र बलीयस्त्वात् तत्र आदिवृद्धिरेव प्रवर्तते अतः कै इति भवति सम्यक् कथयति कशब्दस्य विवरणं ब्रह्मेति मूले कशब्दस्य ब्रह्म इति को ब्रह्म अर्थात् कः अर्थात् ब्रह्म इत्यर्थः तद् मूले तस्य अर्थः उक्तः इत्यर्थः एवं खलु ततः यद्यप्यत्र इत्वविधिबलादेव लोपो न भवति इति भाष्यम् एवं खलु यस्येति चैत्यस्य प्रवृत्तिः न भवति यदि यस्य चैत्यनेन इकारस्य लोपः एव अभिष्टः स्यात् सूत्रकारस्य तर्हि विधानमेव किमर्थं कुर्यात् व्यर्थं खलु अतः इत्वविधानसामर्थ्यादेव प्रकृते लोपः न भवति इति भाष्यं तथापि वस्तुस्थितिकथनमिदं वस्तुस्थितिः नाम शास्त्रीया प्रक्रिया या वर्तते सा इत्थं प्राप्ता भवति तथापि तत्र यस्येति इति लोपे सत्यपि तत्र उपायाः वर्तन्ते नाम परत्वात् आदिवृद्ध्या बाध्यते यदि तु यस्येति लोपस्य यस्येति च इत्यनेन प्राप्यमाणस्य लोपस्य उपायान्तरमेव न भविष्यत् तर्हि तु वक्तुं शक्नुमः स्म आम् इदानीम् एतद् इत्वविधानसामर्थ्यादेव भोः अस्य लोपः न भवति अन्यथा इत्वं व्यर्थम् अतः सा सर्वापि युक्तिः अस्माभिः शास्त्रं सम्यक् दृष्ट्वा आचरणीया भवति इत्यर्थः तस्य प्रयोजनमाह कस्य इत्वस्य वा किमुच्यते श्रीर्देवता अस्य श्रायम् तस्य प्रयोजनमाह इति कथयति खलु व्याख्यातः कस्य किमुक्तं पूर्वं कशब्दस्य विवरणमिति ब्रह्मेति यद्यपि इत्वविधिबलादेव लोपो न भवति इति भाष्यं तथा स्थितिकथनम् इति कथं प्रयोजनं भवति श्रीः देवता अस्य इति श्रायम् इत्युच्यते खलु तर्हि कस्य एव इदादेशः खलु उक्तः वा न वा आमां सत्यं श्री इत्यत्र तु इदादेशो नास्ति भोः तस्य नाम वस्तुस्थितिकथनं यद् वर्तते अत्र अस्ति विवक्षा कस्य व्याख्यातुः पश्यन्तु किमुक्तं लोपात् परत्वात् आदिवृद्धिः अत्र यद्यपि इद्विधिसामर्थ्यात् इद्विधानसामर्थ्यादेव यस्येति लोपः न भवति क्व कि अण नाम कायम् इत्यत्र परन्तु श्री अण इत्यत्र किं करिष्यति वा न वा अत्र तु इद्विधानं नास्ति इति कृत्वा यस्येति च इत्यनेन श्री इत्यस्य ईकारस्य लोपः स्यात्
श्रीर्देवता अस्येति विग्रहे सति यदा तद्धितप्रत्ययः कर्तव्यः सास्य देवता इत्यस्मिन् अर्थे इत्युच्यमानं वर्तते। एवं खलु? अतः प्रकृते तु इद्विधिरपि नास्ति। अतः यस्येति च इत्यस्य वारणं कथं करिष्यति, यस्येति च इति लोपस्य वारणं कथं करिष्यति इति चेत् परत्वात् आदिवृद्ध्या बाधिष्यते। कः यस्येति च इत्यनेन क्रियमाणः लोपः। समीचीनम्। अतः श्री इत्यत्र ईकारस्य लोपः न भवति तेन। यदि तेन ईकारस्य लोपः स्यात् तर्हि तु तत्र श्रम् श्रीदेवता अस्य हविषः तद्हविः श्रम् ईकारस्य लोपानन्तरम् अणयुक्तः भविष्यति श्रम् इति। परन्तु तत्तु अनिष्टं रूपमपेक्षितं श्रायं। तच्च कदा लप्स्यते? यदा इत्त्वविधेः बाधो क्षन्तव्यः। यस्येति इत्यादिना सूत्रेण प्राप्तस्य तत्र अलोपस्य बाधो यदा भविष्यति। सम्यक्। अतः तत्र आदिवृद्धिः भवति। लोपं प्रबाध्य आदिवृद्ध्या श्रै आयादेशे श्राय अश्राय इति रूपं सिद्धं भवति इति अर्थः अत्र अवगन्तव्यः। सम्यक्। इति मूलस्थः विचारः तु सम्पन्नः। कस्येत् इति सूत्रस्थः मूले यः विचारः उक्तः स तु सम्पन्नः। परन्तु अधुना तत्र केचन विशिष्टाः विचाराः व्याख्यायाम् उच्यमानाः वर्तन्ते। तान् अपि वयं पश्यामः। किं कथयति तत् पश्यन्तु। आम्, अत्र इदम् अवधेयं, नाम अत्र अवधानं किञ्चित् कर्तव्यं। तत्र इतः अग्रिमं विचारं भवन्तः शृण्वन्तु, यावत् शक्यम् अवगन्तुं यत्नः विधेयः। कस्येत् इत्यत्र कशब्दस्य अकारान्तस्य षष्ठी एकवचनम् इत्येकः पक्षः। सम्यक्। इति नाम कशब्दः यः अकारान्तः वर्तते तस्य षष्ठीविभक्तेः एकवचनम् इदं वर्तते इति एकः पक्षः। केचन जनाः तथा कथयन्ति। एकः पक्षः तादृशः वर्तते। अस्तु, तर्हि एकः पक्षः इति वार्ता आरब्धा चेत् तर्हि अपरः पक्षः कः इति चेत् तत्र उच्यते सर्वादिगणपठितस्य किं शब्दस्य षष्ठ्येकवचनमिति पक्षान्तरम्। सर्वादिगणे किम् इति शब्दः पठितः खलु, सर्वलिङ्गी। एवं खलु, तस्यापि षष्ठीविभक्तेः एकवचने किम् इति रूपं भवति खलु इति पक्षान्तरं। तर्हि एवं तर्हि अस्माभिः किं ग्राह्यं, कः पक्षः अङ्गीकर्तव्यः। अतः तद्विषये श्रूयताम्, अग्रे कथयति। तत्र आद्यपक्षे कथयति हविः प्रचारे कायानुब्रूहि इति प्रैषः इति निर्विवादम्। प्रथमः पक्षः यः वर्तते, यत्र क इति अकारान्तः शब्दः स्वीक्रियते, तस्य षष्ठी स्वीक्रियते, तत्र हविः प्रचारे, हविः प्रचरणं, हविः प्रचारः, प्रचारः तत्र चरगतौ इति धातुः भवति, अथवा चर चरभक्षणे, भक्षणार्थः अपि सः धातुः भवति। अतः भक्षणं क्रियते, केन क्रियते? अग्न्यादिदेवैः क्रियते। अतः तादृश हविः प्रचारकर्मणि इत्यर्थः। हविः प्रचारे कायानुब्रूहि इति प्रैषः खलु। कायानुब्रूहि इति कश्चन प्रैषः क्रियते। प्रैषशब्दविषये च अस्माभिः तत्र प्रेष्यवरोर्हविषो देवता सम्प्रदाने इति सूत्रपठनसमये अपि पठितम् आसीत्, भवन्तः स्मरेयुः कदाचित्। सम्यक्। अतः
तत्र कथयति प्रैषः नाम कश्चन ऋत्विज् तत्र विद्यमानस्य अन्यस्य तत्र यज्ञपुरुषस्य कृते किमपि वदति, आज्ञां ददाति अथवा विधिं कथयति, एवं कुरु इति। नाम अधुना आहुतिदानं कुरु अथवा एतं मन्त्रं कथय अथवा एतस्य मन्त्रस्य उच्चारणं कृत्वा एवं रीत्या एतं विधानम् अमुकं विधानं कुरु इति एतादृशवचनकथनं यद् भवति तद् प्रैष इति उच्यते। अतः तत्र विधाने वाक्यं, नाम यागादिविधाने वाक्यं किं कायानुब्रूहि इति प्रैषः इति निर्विवादं। नाम तत्र क इत्यस्य नाम अकारान्तस्य षष्ठीविभक्तेः एकवचनं यदा स्वीकुर्मः तदा एतादृशः प्रैषः यः वर्तते सः सङ्गच्छते, तत्र विवादः एव नास्ति इत्यर्थः। कथयति सर्वादिगणबहिर्भूतत्वेन स्मैभावासम्भवात्। नाम प्रयोगं पश्यन्तु, अत्र एषः अस्ति प्रयोगः, अत्र अस्मिन् प्रयोगे विशेषः अस्ति। क्व कायानुब्रूहि, काय अनुब्रूहि इति चतुर्थी अस्ति तत्र। क शब्दः यदा अकारान्तः स्वीकृतः तस्य अकारान्तस्य एव खलु राम, यथा राम इत्यस्य रामाय, क इत्यस्य काय इति खलु भवति। तर्हि प्रकृते अपि काय अनुब्रूहि नाम कः यः वर्तते ब्रह्म तस्मै अनुब्रूहि, तद्देवताम् आदाय प्रैषं कुरु इति। अनुब्रूहि इति प्रैषः क्रियते। प्रैषविषयश्च मया सद्यः विस्तरेण न आख्यायते, यतः प्रेषभ्रूर्हविषो देवतासम्प्रदाने इत्यत्र प्रैषविषयं पठित्वा वयम् अत्र यावत् प्राप्ताः स्मः। अतः विशेषविधानाय तु तत्र द्रष्टुं शक्यते। यद्यपि प्रैषः ज्ञेयः इति मुख्यः विषयः अत्रत्यः नास्ति। अत्र अस्माकं कः विषयः प्रचलति, तत्र कस्येत् इत्यत्र क इति अकारान्तः शब्दः ग्राह्यो वा अथवा किम् इति सर्वनाम सर्वादिगणे पठितः अकारान्तः शब्दः ग्राह्यो वा इति। तर्हि तत्र उच्यते कायानुब्रूहि इत्यत्र तु विवादः एव नास्ति। आद्यं पक्षं यदि स्वीकुर्मः, कुतः तत्र अकारान्तः अस्ति, तस्य चतुर्थी विभक्तेः एकवचने काय इति प्रयोगः सिद्ध्यति इत्यर्थः। कथयति सर्वादिगणबहिर्भूतत्वेन स्मैभावासम्भवात्। सः क शब्दः तु सर्वादिगणे नास्ति। सर्वादिगणे यदि नास्ति तर्हि क इत्यस्मात् ङे प्रत्यये सति तस्य स्थाने स्मै इति आदेशो भवितुं नार्हति। ङे इत्यस्य स्थाने ङे इत्यस्य स्मै इति आदेशस्तु तत्र सर्वनामसंज्ञकेभ्यः शब्देभ्यः विहितस्य एव भवति। अयं तु न सर्वनामसंज्ञकः, अतः अत्र ङेर्यः इत्येव भवति। एवं खलु। इति प्रथमपक्षे क्लेशो नास्ति, विवादः एव नास्ति इति। इदानीं द्वितीयं पक्षम् आलोडयामः। तत्र कथयति किं कथयति, द्वितीयपक्षे तु किं शब्दस्य प्रजापतिनामत्वेन असर्वनामत्वान्न स्मैभावः तत्रापि साधयति। नाम द्वितीयं पक्षं यदि स्वीकुर्मः तदा अपि तत्र काय इति रूपं सिद्ध्यति। कुतः पश्यन्तु, तत्र किं शब्दस्य प्रजापतिनामत्वेन नाम किम् इति, नाम किं शब्दः यः वर्तते सः प्रजापतेः नाम वर्तते। असर्वनामत्वात् न स्मैभावः। नाम कस्यचन व्यक्तिविशेषस्य नाम यदि संजातं, संज्ञा यदि संजाता, तर्हि सर्वादिगणे पठितस्य तस्य शब्दस्यापि सर्वनामसंज्ञा न भवति। अस्माभिः पठितमस्ति किं, संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति खलु पठ्यते। अतः प्रजापतेः नामत्वं तत्र वर्तते, नाम कायानुब्रूहि इत्यादिषु इति प्रसङ्गे, यागादिप्रसङ्गे। अतः कस्यचित् नाम विशिष्टत्वं सञ्जातम् अस्य किम् इत्यस्य शब्दस्य नाम नामविशेषः अयं सञ्जातः इति कृत्वा इदानीं सर्वनामसंज्ञा अस्य न स्थिता। सर्वनामसंज्ञायाः अपाये सति अधुना अत्र ङे स्थाने स्मैभावोऽपि न भवति इत्यर्थः। एवं किल।
किञ्च तत्रैव अग्रे तद् संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति एतमेव भावम् अथवा तमेव आशयम् अग्रेपि कथयन् अस्ति। किं पश्यन्तु, अन्वर्थसंज्ञापदेन का अस्ति अन्वर्थसंज्ञा? सर्वादीनि सर्वनामानि, सर्वनाम इति संज्ञा। किं तत्र अन्वर्थत्वम्? अर्थात् सर्वेषां नामानि सर्वनामानि इति खलु उच्यते। अतः कथयति अन्वर्थसंज्ञाबलेन एकार्थवृत्तेः संज्ञाशब्दस्य, नाम संज्ञाशब्दः तु एकार्थवृत्तिः भवति। एकार्थवृत्तिः यस्य सः एकार्थवृत्तिः अथवा एकार्थे वृत्तिः वर्तनं यस्य सः एकार्थवृत्तिः कः? संज्ञाशब्दः। नाम एकमेव अर्थं कथयति, यस्य नाम वर्तते, यस्य संज्ञा वर्तते तमेव कथयति, न तु अन्यम् अथवा न च सर्वान्। कथयति सर्वनामत्वाभावात्, नाम सर्वनामत्वं नास्ति। तथा च कायानुब्रूहि इत्येव प्रैषः। तथापि नाम तत्र पठितः शब्दः किम् इति गृहीतः, तदापि तत्र कायानुब्रूहि इति रूपं भविष्यति, काय इति रूपं भविष्यति। कुतः? यतः तस्य सर्वनामसंज्ञा नास्ति। सर्वादिगणे सः पठितः, सम्यक् अङ्गीकुर्मः, परन्तु सर्वनामसंज्ञा तस्य नास्ति। सर्वनामसंज्ञा तु तस्य यदि उपसर्जनत्वं नास्ति अथवा संज्ञात्वं नास्ति तदैव भवति इति अपि नियमः अस्माभिः पूर्वं पठितः एव अस्ति। तदापि काय इति प्रयोगः कथम् इति चेत् किं शब्दः? त्यदादिनामः, एवं खलु। तेन मकारस्य अत्वं नैव, किमः कः इति खलु। किमः कः इत्यस्य किं निमित्तं वर्तते एकवारं द्रष्टव्यम्। यतः त्यदादिषु तु द्विपर्यन्तानामेवेष्टिः इति खलु उच्यते। अतः किमः कः किमुच्यते? किम् इत्येतस्य कः इति एवम् आदेशः भवति विभक्तौ परतः। सम्यक् सम्पन्नः विषयः। अतैव प्रथमाविभक्तेः एकवचने कः इति खलु श्रूयते। अतः विभक्तिः परतः अत्रापि वर्तते, अतः क इति आदेशः, अतः क इति लभ्यते। ततः चतुर्थीविभक्तेः एकवचने काय रामाय इतिवत् इत्यर्थः, अथवा सर्वाय इतिवत्। कुतः? सर्वनामसंज्ञा नास्ति इति कृत्वा। इति एकः उपायः। अन्यत् कथयति, यद्वा प्रजापतेः सर्वात्मकत्वेन, उपायान्तरमपि कथयति। प्रजापतिः सर्वात्मकत्वं भजते। प्रजापतिः कः? ईश्वरः इत्यर्थः। तत् सर्वात्मकत्वं तस्य वर्तते। नाम प्रजापतिः इति सर्वेषु अपि वर्तते अभेदेन इत्यपि कश्चन पक्षः वेदान्तस्य। एवं खलु। भेदेन वा अभेदेन वा, यथा आकाशः सर्वेषु वस्तुषु भवति तद्वत् सः ईश्वरः सर्वव्यापकोऽपि सर्वेषु वस्तुषु भवति। आं, भेदः एतावानेव, तत्तद्वस्तुः आकाशो न, अथवा आकाशं न, आकाशं तत्तद्वस्तुनि भवति इति। अतः प्रजापतेः सर्वव्यापकत्वात् सर्वात्मकत्वम् अपि यदि कथयामः तर्हि तत्र उच्यते सर्वात्मकत्वेन। तन्नाम्नः किं शब्दस्य, तस्य नाम किम् इति। नाम यदि सर्वात्मकत्वं वर्तते प्रजापतेः इति अङ्गीकुर्मः यदि, तर्हि तदा सर्वेषां नामानि इति, अथवा सर्वेषां नाम इति अन्वर्थसंज्ञात्वं भजते। तदा तु किं शब्दस्य सर्वनामसंज्ञा अस्ति एव। तत्र कथयति तर्हि अग्रे, किं शब्दस्य सर्वनामत्वात् कस्मा अनुब्रूहि इत्येव सम्प्रैषः इति भाष्ये प्रपञ्चितम्। तर्हि तु तस्य सर्वनामसंज्ञा अस्ति, तथा कस्मै इति प्रयोगः भविष्यति। कस्मै इति आयादेशे सति, यतः
अनुब्रूहि इत्यस्य अ इति अच् रूपः अच् परतः वर्तते। अथ आयादेशे सति कस्माय अनुब्रूहि, ततः लोपशाकल्यस्य इत्यनेन लोपे कृते कस्मा इति भवति। एवं खलु? तर्हि तत्र उच्यते कस्मा अनुब्रूहि इत्येव सम्प्रैषः। तदा यदि सर्वनामसंज्ञा वर्तते तदा तु कस्मा अनुब्रूहि इत्येव तत्र सम्प्रैषः कर्तव्यः। सम्यक् इति भाष्ये प्रपञ्चितम् इति भाष्यकारः कथयति। विस्तरार्थं तु भाष्यम् अपि अत्र द्रष्टव्यं। सम्यक्। कदाचित् इदं प्रयोगद्वयमपि श्रूयमाणं स्यात्। कायानुब्रूहि, कस्मा अनुब्रूहि इति। नाम सर्वनामत्वपक्षे अपि प्रजापतिः किं शब्देन अवगम्यमानः भवेत्? उक्तया युक्त्या। क शब्दः यः अकारान्तः वर्तते स तु अस्ति एव, स च अस्माभिः पठितः अपि इति भाष्ये प्रपञ्च। अस्तु, अग्रे किं कथयति? एवञ्च भाष्यस्य एतादृशीं तत्र व्यवस्थाम् आदाय अन्यत्रापि सः व्यवस्थां सूचयन् अस्ति अस्माकं व्याख्याता। किं कथयति पश्यन्तु। एवञ्च विष्णुसहस्रनामसु, विष्णुसहस्रनामस्तोत्रं खलु वर्तते, यत्र सहस्रं नामानि विष्णोः तत्र उक्तानि वर्तन्ते। कथयति? विष्णुसहस्रनामसु विश्वं विष्णुः इति तत्र उच्यते। विश्वं विष्णुः इति। एको नैकः सर्वः कः किं यत्तत् पदम् अनुत्तमम्। एकक्षणम् आगच्छामि। मम पाठः किञ्चित् तत्र भ्रष्टः अस्ति। नैकः इत्येतदनन्तरं सवः इति जातमस्ति, सर्वः इति कर्तव्यं खलु इति अहं चिन्तयामि। एको नैकः सर्वः कः किं यत्तत् पदम् अनुत्तमम् तत्र इति पठितविश्वादिशब्देषु अपि अयं न्यायस्तुल्यः इति। तत्र विश्वम् इति शब्दः पठितः। विश्वशब्दः सर्वनामशब्दः भवति खलु। ततः एकः सर्वनामशब्दः वर्तते। सर्वः सर्वनामशब्दः वर्तते। कः सर्वनामशब्दः वर्तते। किं सर्वनामशब्दः वर्तते। एवं खलु। तर्हि तत्र विष्णुः नाम कः इति विष्णोः अपि नाम भवति। एवं खलु। विष्णोः तत्र कः इति नाम अस्ति। कः इति नाम अस्ति यदि, तर्हि सः अकारान्तः शब्दः इति अवगन्तव्यं। कुतः? यतः किम् इत्यपि पठितं। किम् इत्यपि तस्य नाम वर्तते। तर्हि किम् इति नाम कथम् उक्त? या युक्तिः पूर्वम् उक्ता। किं? सर्वात्मकत्वं विष्णोः वर्तते। विष्णुर्व्याप्तौ वेवेष्टि सर्वं जगत् यः सः विष्णुः। विष्णुर्व्याप्तौ इति धातोः खलु सम्पद्यते विष्णुः इति। अतः अत्रापि एषु नाम विष्णुसहस्रनामसु एवं रीत्या कः किम् इति इमानि नामानि भिन्नानि यानि दृश्यन्ते, तत्र नामभेदः यः दृश्यमानः वर्तते, तत्रापि कः इत्यत्र अकारान्तः स्वीकर्तव्यः, किम् इत्यत्र च सर्वनामसंज्ञकः एव स्वीकर्तव्यः, परन्तु तत्र तस्य सर्वात्मकत्वेन एव तत्र सर्वनामत्वं निर्वाह्यम्। कथयति? तथा च विश्वस्मै नमः, विश्वाय नमः इत्यादि प्रयोज्यम् इत्यास्तां प्रासङ्गिकं। तत्र विश्वस्मै नमः एवं खलु। विश्वाय नमः उक्तं खलु। विश्वं विष्णुः इति। यदा तु तस्य सर्वात्मकत्वं नास्ति, केवलस्य विष्णोः एव संज्ञा इति उच्यते, तदा तु विश्वाय नमः। कुतः? सर्वनामसंज्ञा न भविष्यति अतः। यदा तु सर्वात्मकत्वं भविष्यति, अन्वर्थसंज्ञात्मं विश्वशब्दस्य गतम् अस्माभिः विवक्षितं भवति, तदा तु स्मै आदेशोऽपि भविष्यति। कुतः? तादृशविवक्षायां विश्वशब्दस्य तत्र सर्वनामसंज्ञात्वात् इत्यर्थः।
इत्यादि प्रयोज्यं नाम इत्यादयः प्रयोगाः कर्तव्याः इति आस्थां प्रासङ्गिकं नाम प्रसङ्गवशादिदं सर्वम् उक्तम्। यद्यपि शब्दविषये तु तत्र प्रसङ्गः अस्ति, परन्तु विष्णुसहस्रनामसु अपि प्रसङ्गवशात् तत्र विश्वशब्दमादाय अथवा कः किम् इत्यादयः ये च शब्दाः अत्र अन्येपि उपन्यस्ताः तेषां विषये मया प्रसङ्गवशादत्र उक्तम् इति आस्तां भवतु, पर्याप्तम्। अधुना इदानीम् अग्रिमं सूत्रं द्रक्ष्यामः। अग्रिमं च सूत्रं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे तावत् एतावानेव विषयः अत्र अस्माभिः पठितः। एवञ्च कस्येत् इति सूत्रगतः विचारः अपि सम्पन्नतां गतः। अयं पाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च नवमः पाठः एषः रक्ताद्यर्थकप्रकरणस्य सम्पन्नतां गतः। अग्रिमे पाठे पुनः मेलनं भविष्यति। नमः सर्वेभ्यः श्रोतृभ्यः।